ओम शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्मविद्या सम्प्रदायकर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ नमो भगवते वैवस्वताय मृत्यवे ब्रह्मविद्याचार्याय नचिकेतसे च। द्वितीय अध्यायस्य तृतीया वल्ली प्रथमः मन्त्रः। एकवारम् उच्चारणं कुर्मः। ऊर्ध्वमूलो वाक्शाख ऊर्ध्वमूलो वाक्शाख एषोऽश्वत्थः सनातनः सनातनः तदेव शुक्रं तद्ब्रह्म तदेवामृतमुच्यते तदेवामृतमुच्यते तस्मिन् लोकाः श्रिताः सर्वे तस्मिन् लोकाः सर्वे तदुनात्येति कश्चन तदुनात्येति कश्चन एतद्वै तत् एतद्वैतत् ऊर्ध्वमूलो वाक्शाख तदेव शुक्रं तद्ब्रह्म तदेवामृतमुच्यते तस्मिन् लोकाः सर्वे तदुनात्येति कश्चन एतद्वैतत्।
तूलावधारणेन एव मूलावधारणं वृक्षस्य क्रियते लोके यथा एवं संसारकार्यवृक्षावधारणेन तन्मूलस्य ब्रह्मणः स्वरूपावधिधारयिषया इयं षष्ठी वल्ली आरभ्यते। संगते वयं दृष्टवन्तः तूलावधारणेन। तूलावधारणम् इत्युक्ते किम्? तूलावधारणम् अर्थात् शाल्मल्यादितूलदर्शनेन अदृष्टमपि वृक्षमूलं यथा अस्ति इति अवधार्यते तद्वत् अदृष्टस्यापि ब्रह्मणः अवधारणाय इति तूलावधारणम्। इत्युक्ते यथा शाल्मली इत्यादि तूलदर्शनेन शाल्मल्यादि अर्थात शाल्मली कार्पासः इति। शाल्मली द्वारा अपि कार्पासः लभ्यते, कार्पास वृक्ष द्वारा अपि कार्पासः लभ्यते, तस्य साक्षात् नामेव कार्पासः इति। अतः शाल्मली नाम कार्पासः एव इति ज्ञातव्यम्। शाल्मली वृक्षः इत्युक्ते कार्पासवृक्षः एव। तदपि द्वित्रप्रकारकाणां कार्पासानां प्राप्तिः भवति अस्माकं। तेषु शाल्मल्यादि आदिपदेन अन्ये ये कार्पासादिवृक्षाः भवन्ति येषां द्वारा तूलानां निर्माणं तूलिकानां निर्माणम् इत्युक्ते उष्णकाले शीतकाले शीतरक्षणाय आच्छादनाय अस्माभिः यथा संसाधनानि सन्ति, अतः तदेव आच्छादनम् इत्यादिकम् आस्तीर्णम् आच्छादनं तस्मात् निर्मीयते। यथा कम्बलं भवति तद्वत्। तो तूलः तूलः इत्युक्ते कार्पासः। शाल्मल्यादि तूलदर्शनेन अर्थात् कार्पासादि वृक्षाणाम् अथवा वृक्षेभ्यः प्राप्यमाणं यत् तूलं भवति, कार्पासः भवति, तत् कार्पासदर्शनेन अदृष्टमपि वृक्षमूलम् इत्युक्ते कार्पासः दृष्टः परन्तु वृक्षमूलं तु न दृष्टं। परन्तु तस्मात् कार्पासः अस्ति चेत् एतत् कुतः लभ्यते इत्यादि रूपेण यदा चिन्तनं क्रियते, विचारः क्रियते, तदा तस्य मूलस्य अवधारणं क्रियते, मूलम् अवधार्यते। तद्वत् यथा तथैव जगत् दृष्ट्वा जगत् कुतः प्राप्तं कुतः आगतम् एतस्यपि किमपि मूलं स्यादेव इति एवं यदा विचारः क्रियते तदा ब्रह्मणः अवधारणं भवति, ब्रह्मणः निर्णयः भवति। अतः एतदर्थम् इति न्यायः उच्यते। तूलावधारणेन मूलावधारणम् इति न्यायः। एवं तूलावधारणेन मूलनिश्चयः क्रियते। मूलनिश्चयः क्रियते इत्युक्ते किम्? अर्थात् कार्यं दृष्ट्वा कारणस्य निश्चयः। कार्यावधारणेन कारणावधारणम् इत्युक्ते कार्यस्य निश्चयेन इत्युक्ते कार्यज्ञानेन मूलनिश्चयः, मूलज्ञानं, कारणज्ञानं, तस्य कारणनिश्चयः क्रियते इति। संसाररूपवृक्षस्य मूलं किम् इति प्रश्नः। विचारद्वारा मनीषिणः किं वदन्ति? ब्रह्म एव संसाररूपवृक्षस्य मूलम् इति। एवं ब्रह्म एव संसाररूपवृक्षस्य मूलम् इति निर्धारणं कथं ते कुर्वन्ति, केन न्यायेन कुर्वन्ति? सः एव न्यायः उच्यते तूलावधारणेन मूलावधारणम्। अतः एतदर्थमेव एषा वल्ली इत्युक्ते अध्यायस्य एतत् प्रकरणम् अत्र आरभ्यते। द्वितीयाध्यायस्य एतत् तृतीयं प्रकरणम् इत्युक्ते अन्तिमप्रकरणम् इदानीम् आरभ्यते। एषा वल्ली यथा अस्माभिः अत्र विचारितं तूलम् अर्थात् कार्पासः। कार्पासः किमस्ति? कार्यम्।
कार्पासः कार्यं यथा वस्त्रम् अस्माकं वस्त्रमस्ति तर्हि वस्त्रम् इति पश्यामः तदा वस्त्रम् इति कार्यम् एतस्य वस्त्रस्य कारणं किमस्ति सूत्राणि वस्त्रं कार्यं सूत्राणि कारणं सूत्राणां द्वारा वस्त्रनिर्मितिः अभवत् इदानीं सूत्राणि यानि सन्ति तानि अपि कार्यं तदा तेषां सूत्राणां मूलं किमस्ति कार्पासः अतः वस्त्राणां कार्यं सूत्राणि वस्त्राणां कारणं वस्त्रं कार्यं वस्त्रस्य कारणं सूत्रं सूत्रं कार्यं सूत्रस्य कारणं कार्पासः कार्पासः अपि कार्यं कार्पासस्य कारणं कार्पासवृक्षः यस्मात् वृक्षात् कार्पासः उपलभ्यते कार्पासवृक्षस्यपि कारणं किं कार्पासबीजः बीजतः एव वृक्षः उत्पद्यते एवं वस्त्रं दृष्ट्वा सूत्रं दृष्ट्वा कार्पासं दृष्ट्वा कार्पासबीजपर्यन्तं दृष्टिः इति उच्यते अतः तूलम् इत्युक्ते कार्पासः अस्ति एवं अनुसंधानेन गवेषणेन किं ज्ञायते यत् एतद् शाल्मली कार्पासः इत्यादि एतेषाम् उत्पत्तिः यस्मात् वृक्षात् भवति तस्य वृक्षस्यापि उत्पत्तिः कस्माच्चित् बीजात् भवति तद् बीजः सः बीजः एव तस्य मूलम् इति बीजः एव अंकुरं प्राप्य वृक्षः भवति कार्पासतः अन्वेषणं प्रारब्धं बीजं यावत् गतम् एतदेव उच्यते कार्यं दृष्ट्वा कारणबोधः इति एतत् सम्पूर्णं जगत् कार्यं वर्तते वयम् एतस्य निर्माणं तु न कृतवन्तः संचालकाः अपि वयं तु न स्मः अर्थात् जगत् अस्ति जगतः निर्माणमपि जातं जगतः सम्यक्तया सञ्चालनमपि भवति अतः एतत् सर्वं केन निर्मितं केन सञ्चाल्यते कथं तिष्ठति इति प्रश्नः कृतः चेत् तस्य उत्तरं प्राप्तव्यम् अतः एतत् सम्पूर्णं जगत् कार्यं वर्तते एवं चेत् कुतः आगतम् एवं सुचारु सञ्चालनमपि केन क्रियते इति इत्थं कार्यं दृष्ट्वा तस्य कार्यस्य मूलं किम् तदन्वेषणं करणीयम् अतः तूलावधारणेन मूलावधारणमिति संसाररूपकार्यम् इत्युक्ते संसारवृक्षः तत्र वृक्षः इति रूपकत्वेन उच्यते यथा वृक्षः वृक्षः भवति भाष्ये वृक्षशब्दस्य विवेचनं क्रियते यथा वृक्षः वृक्षः अस्ति तथैव संसाररूपवृक्षः एवं एतद्द्वारा एतस्य संसारवृक्षस्य कारणीभूतम् इत्युक्ते मूलं यदस्ति तस्य निर्धारणम् इत्युक्ते परमात्मा एव अतः परमात्मा एतद् जगत् दृष्ट्वा ब्रह्माण्डं दृष्ट्वा परमात्मा निर्धार्यते इति तात्पर्यम् गीतायाः 15ध्याये यथा अयं मन्त्रः तथैव तत्र किञ्चित् भिन्नशब्दैः इत्युक्ते पदान्तरेण शब्दान्तरेण उक्तं भवति ऊर्ध्वमूलमधः शाखम् अस्त्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् सह एव अर्थात भगवद्गीतायां भगवता उपनिषदः मंत्रः एव स्वीकृतः अयं मंत्रः किञ्चित् शब्दपरिवर्तनेन तत्र भगवता निर्दिष्टः इति तात्पर्यम्
इत्युक्ते मन्त्रः एव अस्ति। अयमेव मन्त्रः अस्माकं पुरतः। एकवारं पुनः मन्त्रम् उच्चारयामः। ऊर्ध्वमूलो अवाक्शाख एषोऽश्वत्थः सनातनः सनातनः तदेव शुक्रं तद्ब्रह्म तदेव शुक्रं तद्ब्रह्म तदेवामृतमुच्यते तदेवामृतमुच्यते तस्मिन् लोकाश्रिताः सर्वे तस्मिन् लोकाः सर्वे तदुनात्येति कश्चन तदुनात्येति कश्चन एतद्वै तत् एतद्वै तत् ऊर्ध्वमूलो एषोऽश्वत्थः सनातनः सनातनः तदेव शुक्रं ब्रह्म तदेवामृतमुच्यते तस्मिन् लोकाः सर्वे तदुनात्येति कश्चन एतद्वै तत् ऊर्ध्वमूलः अवाक् शाखः एषः अश्वत्थः सनातनः तदेव शुक्रं तत् ब्रह्म तदेव अमृतम् उच्यते तस्मिन् लोकाः श्रिताः सर्वे तदु न अत्येति कश्चन एतत् वै तत् इति विच्छेदः। अन्वयं पश्यामः। ऊर्ध्वमूलः अवाक्शाखः अश्वत्थः एषः सनातनः। एषः इत्युक्ते वृक्षः इति। वृक्षस्य कृते एषः ऊर्ध्वमूलः अवाक्शाखः इति एकैकं पदं विशेषणम्। ऊर्ध्वमूलः अवाक्शाखः अश्वत्थः एषः सनातनः तत् ब्रह्म तदेव शुक्रम अथवा तदेव शुक्रम तद् ब्रह्म तदेव शुक्रम तद् ब्रह्म तत् एव अमृतम् उच्यते तस्मिन् सर्वे लोकाः श्रिताः तदु न कश्चन अत्येति एतत् वै तत् इति। प्रतिपदम् एकवारम् अर्थं पश्यामः। ऊर्ध्वमूलः मूलः मूलः इत्युक्ते शिफा शिफा इति तस्य पर्यायवाची शब्दः अस्ति। ऊर्ध्वशिफा ऊर्ध्वमूलः इत्युक्ते ऊर्ध्वशिफा इत्युक्ते जडानि तस्य जडानि वृक्षादीनां जडानि अधः भवन्ति परन्तु एतस्य वृक्षस्य जडानि मूलानि शिफाः कुत्र सन्ति ऊर्ध्वम् उपरि इति अतः ऊर्ध्वशिफा ऊर्ध्वमूलः। अवाक् शाखः शाखा इत्युक्ते प्ररोहः इति शाखा अवाक् शाखा इत्युक्ते अधः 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 प्ररोहाः इति शब्दार्थः। अश्वत्थः अश्वत्थः इत्युक्ते अश्वत्थवृक्षः
पिप्पलवृक्षः इत्यादि। एषः सनातनः। सनातनः इत्युक्ते नित्यः। तदेव, तदेव इत्युक्ते तत् ब्रह्म, पूर्वोक्तं ब्रह्म इति। पूर्वोक्तं ब्रह्म शुक्रम। शुक्रम इत्युक्ते शुभ्रम, शुद्धम, अर्थात प्रकाश रूपम इति, निर्मलम। तद् ब्रह्म इत्युक्ते परमात्म चैतन्यम। तदेव अमृतम। अमृतम इत्युक्ते तदेव, तदेव इत्युक्ते पूर्वोक्तमेव। अमृतम, अमृतम इत्युक्ते अविनाशी। उच्यते, कथ्यते। सर्वे लोकाः इत्युक्ते ब्रह्मांडं सर्वं, समस्ताः जनाः इत्युक्ते तस्मिन्, तस्मिन् इत्युक्ते ब्रह्मणि। श्रिताः, श्रिताः इत्युक्ते आश्रिताः, तदाधारेण स्थिताः। न कश्चन, न कश्चित्। तदु, तदु इत्युक्ते तदेव, उ इत्युक्ते एव इति, तदेव। अत्येति, तो न अत्येति, न अत्येति इत्युक्ते नातिवर्तते, अर्थात तत् ओवरटेक कर्तुं न शक्नोति इत्यर्थः। एतद्वै तत्, अर्थात भवतः पृष्टस्य प्रश्नस्य उत्तरमिति। एतद्वै तत् प्रश्नोत्तरमिति तात्पर्यम्। एवं कथनं किमस्ति? एतद् यत् जगत्, सामान्यः अर्थः एतद् यत् जगत् अस्ति, एतद् जगत्, एतस्य वृक्षरूप कल्पना क्रियते, अर्थात् जगत् रूप वृक्षः एषः। यथा सामान्य वृक्षाणां मूलानि भवन्ति तथैव एतस्य वृक्षस्यपि मूलमस्ति। यथा सामान्य वृक्षाणां शाखाः भवन्ति तथा एतस्यपि शाखाः सन्ति। यथा सामान्य वृक्षाणां पर्णानि भवन्ति तथा एतस्यपि पर्णानि सन्ति। एवं वृक्ष रूप कल्पना क्रियते जगतः। अतः वृक्ष रूपम् एतत् जगत्, अथवा जगत् रूप वृक्षः अयम्। एतत् जगत्, एतस्य शाखा कथमस्ति, मूलं कथमस्ति, अतः सूचयति एतस्य मूलानि उपरि सन्ति। वृक्षाणाम् अधः भवन्ति परन्तु एतस्य वृक्षस्य उपरि मूलानि सन्ति। एतस्य वृक्षस्य अधः शाखाः सन्ति। एषः वृक्षः कीदृशः अस्ति? अश्वत्थः अस्ति, सनातनः अस्ति, पिप्पलवृक्षः इव अस्ति। तथा सदा सर्वदा अन्यवृक्षाणां पर्णानि सर्वाणि निस्सरन्ति, केवलं वृक्ष काष्ठमिव दृश्यते, शुष्कमिव, परन्तु पिप्पलवृक्षस्य तथा न भवति, सदा सर्वदा पर्णानि भवन्ति। एकं पर्णं गच्छति, 10 पर्णानि आगच्छन्ति। एवं निरन्तरम् इत्युक्ते एकरूपं दृश्यते। एवं एतदपि कथमस्ति? सनातनः अस्ति। सनातनः इत्युक्ते जगत् अस्माकं कृते कथमस्ति इति। एवं एतस्य वृक्षस्य यत् एतत् मूलत्वम्, अर्थात कारणं वर्तते, तत् कारणं ब्रह्म एव अस्ति। तस्मादेव एतत् जगत् प्राप्तं। तत् ब्रह्म शुभ्रं, निष्कलं, निर्मलं, तदेव ब्रह्म अमृतम् उच्यते। तस्मिन्नेव ब्रह्मणि एतत् सम्पूर्णं जगत् ब्रह्माण्डं स्थितमस्ति। अतः ब्रह्म अतिरेकं न कोऽपि न कश्चिदपि कर्तुं शक्नोति, यतोहि तस्मिन्नेव अस्ति, तस्मात् बहिः कुत्र गच्छेत् इति तात्पर्यम्। एवं एतदेव भवतः प्रश्नस्य उत्तरमिति सामान्यः अर्थः अस्ति। इदानीं भाष्यं पश्यामः। विस्तृत अर्थः, विस्तृतम् अर्थं भगवान् भाष्यकारः भाष्ये निर्दिशति। भाष्यं पश्यामः। ऊर्ध्वमूलः, ऊर्ध्वमूलः ऊर्ध्वं मूलं यत्तत् विष्णोः परमं पदम् अस्य इति सः
ऊर्ध्वमूलं ऊर्ध्वमूलं यत् यत् परमं पदं मोहो परमं पदं तमस्येति तमस्येति सः सः अयम् अव्यक्तादिस्थावरान्तः संसारवृक्षः ऊर्ध्वमूलः। अयम् अयम् अव्यक्तादिस्थावरान्तः संसारवृक्षः ऊर्ध्वमूलः ऊर्ध्वमूलः वृक्षश्च वृश्चनात् वृक्षश्च वृक्षणात् जन्म जरा मरण शोकाद्यनेकानर्थात्मकः। जन्म जरा मरण शोकाद्यनेकानर्थात्मकः प्रतिक्षणम् अन्यथा स्वभावः। प्रतिक्षणम् अन्यथा स्वभावः मायामरीच्युदक गन्धर्व नगरादिवत् मायामरीच्युतगन्धर्वनगराधिपत् दृष्ट नष्ट स्वरूपत्वात् दृष्टनष्टस्वरूपत्वात् अवसाने च वृक्षवत् अभावात्मकः। अवसाने च वृक्षवत् अभावात्मकः कदलीस्तम्भवत् निस्सारः। कदलीस्तम्भवत् निस्सारः अनेकशतपाखण्ड बुद्धिविकल्पास्पदः। अनेकशतपाखण्डबुद्धिविकल्पास्पदः तत्त्वविजिज्ञासुभिः अनिर्धारित इदं तत्त्वः। वेदांत निर्धारित परब्रह्म मूल सारः। अविद्या काम कर्मा व्यक्त बीज प्रभवः। अपर ब्रह्म विज्ञान क्रिया शक्ति द्वयात्मक हिरण्यगर्भांकुरः। सर्व प्राणि लिंग भेद स्कंधः। तत्तृष्णा जलासेकोद्भूत दर्पः। बुद्धीन्द्रिय विषय प्रवालांकुरः। श्रुति स्मृति न्याय विद्योपदेश पलाशः। यज्ञदान तप आद्यनेक क्रियासु पुष्पः। सुख दुःख वेदनानेक रसः। प्राण्युपजीव्यानंत फलः। तत्तत् तृष्णा सलिलावसेक प्ररूढ़ जड़ीकृत दृढ़बद्ध मूलः। इदानीम् अर्थं पश्यामः। अत्र भगवान् भाष्यकारः एतस्य संसारस्य सर्वं स्वरूपम् अस्माकं पुरतः स्थापयति। कीदृशः अयं संसारः?
वृक्षरूप कल्पना क्रियते चेत् वृक्षे यद्यत् अस्माभिः द्रष्टुं शक्यते तत्तत् सर्वम् एतस्मिन् संसारेऽपि द्रष्टुं शक्यते। अतः एकैकम् अंशम् उद्धृत्य अत्र भगवान् भाष्यकारः व्याख्यां कुर्वन्नस्ति। ऊर्ध्वमूलः, ऊर्ध्वमूलः इति मन्त्रस्य प्रथमं पदमस्ति। प्रतीकत्वेन स्वीकृतं प्रथमं पदम् ऊर्ध्वमूलः। ऊर्ध्वमूलः इत्युक्ते किम्? ऊर्ध्वं मूलं यस्य अथवा अस्य, अत्र भाष्ये विग्रह प्रदत्तः अस्ति, परन्तु विग्रहेण सह प्रतिपदम् अर्थः अपि भवति, विग्रहस्यापि अर्थः भवति, विग्रहः भवति विग्रहस्यापि अर्थः भवति। अतः विग्रहः किञ्चित् ध्यानपूर्वकं द्रष्टव्यः। ऊर्ध्वं मूलम् अस्य इति सः अयम् ऊर्ध्वमूलः इति। तो ऊर्ध्वं मूलम् अस्य, अस्य इत्युक्ते कस्य? कस्य अर्थात् विष्णोः, परमात्मनः। तो ऊर्ध्वं मूलं यत्, ऊर्ध्वं मूलं यत् ऊर्ध्वमूलं। तो ऊर्ध्वमूलं कस्य इति? एकं तु ऊर्ध्वं मूलम् इति ऊर्ध्वमूलं कर्मधारय समासः, परन्तु ऊर्ध्वं मूलं कस्य? बहुव्रीहि अन्यपदार्थे। अतः अस्य, अस्य इत्युक्ते कस्य? विष्णोः, परमात्मनः। तस्य ऊर्ध्वं मूलम् इत्युक्ते परमं पदम्। तो ऊर्ध्वं मूलं यत् तत् ऊर्ध्वमूलं। कस्य तदूर्ध्वमूलं? विष्णोः। कीदृशम् ऊर्ध्वमूलं विष्णोः? परमं पदम्, अर्थात् परमं स्थानं। विष्णोः यत् परमं पदं, परमं स्थानं, तद् अस्य, अस्य ऊर्ध्वमूलम् इत्युक्ते अस्य वृक्षस्य जगतः इति तात्पर्यम्। अस्य जगतः मूलम् इति। अस्य जगतः मूलं कुत्र वर्तते? ऊर्ध्वम् इत्युक्ते विष्णुः एव अस्य मूलमिति। तो सः अयम् इत्युक्ते एतद् यत् जगत्, अयं संसारः, संसाररूपवृक्षः, तस्य अयम् अव्यक्तादि स्थावरान्तः संसारवृक्षः। अयं संसारवृक्षः कीदृशः अस्ति? अव्यक्तादि स्थावरान्तः इत्युक्ते स्थावरान्तः, स्थावरम् अन्तं यस्य इत्युक्ते व्यक्तं जगत्, अस्माकं पुरतः विद्यमानम् एतद् यत् जगत्, एतदेव जगत् यदा लयं प्राप्नोति तदा कथं भवति? अव्यक्तं भवति। उदाहरणं यथा एकः लघु बीजः भवति। वटवृक्षः अस्माभिः दृष्टः। वटवृक्षस्य बीजं स्वीकरोति चेत् तद् बीजं यदा त्रोटयति एकम् अंडमिव, तदा तस्मिन् लघु लघु बीजानि भवन्ति। अत्यन्तं लघु बीजं श्यामाकं यथा भवति तथा सर्षप इव ततोपि लघु बीजं तस्य भवति। सर्षप बीजस्य कदाचित् अष्टमः नवमः अंशः स्यात् तस्य बीजस्य, वटवृक्षस्य एकस्य बीजस्य। तस्मिन् एकस्मिन् लघु बीजे महावृक्षः भवति। तदेव सः महावृक्षः वटवृक्षस्य महान् आकारः। तस्य आयुपुरस्सरं पश्यामः चेत् तस्मिन् लघु बीजे अव्यक्तरूपेण अस्ति। अतः अयं संसारः, एतत् जगत् अपि, ब्रह्माण्डमपि इदानीम् एतद्यत् एवं बृहदाकारेण दृश्यते, यस्य सीमा इतोपि अस्माभिः प्राप्तुं न शक्यते, एतस्य ब्रह्माण्डस्य अव्यक्तरूपं लघुरूपम् एतत् तद् ततः आरभ्य एतावत् पर्यन्तं स्थावरान्तः अयं संसारवृक्षः। एतस्य संसारवृक्षस्य मूलं यदस्ति तत् कुत्र? ऊर्ध्वम् इति। अतः अयं संसारवृक्षः ऊर्ध्वमूलः। वृक्षः इत्युक्ते तो वृक्षश्च
व्रश्चनात् वृक्षः। ओव्रश्चु छेदने इति धातुः अस्ति। ओव्रश्चु छेदने इति छेदनार्थे धातुः अस्ति। अस्य धातोः प्रत्ययसहितं रूपं भवति वृक्षः। सप्रत्ययान्तः सप्रत्ययान्तं पदं भवति वृक्षः इति। इत्युक्ते यस्य छेदनं क्रियते सः वृक्षः। अत्र संसारवृक्षस्य छेदनमपि क्रियते। एतस्य संसाररूपवृक्षस्य जन्म मृत्यु इत्यादि युक्तस्य संसारस्य छेदनमपि क्रियते। अतः प्रसिद्ध वृक्ष साम्यात् अत्र वृक्षः इति उच्यते। यथा वृक्षः वृक्षस्य छेदनं संभवति तथा एतस्यपि अस्माकं जन्म मरण रूप जगतः अपि छेदनं संभवति। अतः वृक्षरूपेण उक्तम् इति। एवं वृक्षश्च व्रश्चनात् वृक्षः इति, अर्थात ओ व्रश्चु इति छेदने धातुः अस्ति। धातुम् अधिकृत्य क्रियापदम् अधिकृत्य वृक्ष शब्दस्य व्याख्या कृता। कथं छेदनं संभवति, कथं भवति? तो जन्म जरा मरण शोकादि अनेक अनर्थात्मकः। इत्युक्ते एतस्मिन् संसार वृक्षे बहवः अनर्थ स्वरूपाः अर्थात बहूनि अनर्थ रूपाणि सन्ति। कीदृशानि अनर्थ रूपाणि सन्ति? अनेक अनर्थात्मकः अर्थात अनेके न एके नैके अनर्थात्मकाः स्वरूपाणि सन्ति। किं किं तदा? जन्म इति एकम् अनर्थमेव। जरा इत्युक्ते जरा इति कथनेन जन्म जरा मरण इति कथनेन षड्भाव विकाराः गृहीतव्याः। जायते, अस्ति, जायते, वर्धते, विपरिणमते, अपक्षीयते, विनश्यति इति षड्भाव विकाराः सन्ति। एते सर्वे भाव विकाराः अनर्थात्मकाः एव सन्ति, अनर्थाः सन्ति। अतः जन्म जरा वृद्धावस्था इत्यादि मरणं पुनः एतेषु शोकादिकं सर्वेषां कष्टं दुःखं शोकाः इत्यादयः। शोकादिकम् इत्युक्ते शोकः चेत् हर्षः अपि अस्ति। हर्षः न तिष्ठति। शोकः हर्षः उत्साहः अतिरेकः क्रोधः लज्जा ह्रीर्वी एतत् सर्वमेते सर्वेपि दुर्गुणाः। एते अनेक अनर्थात्मकः अयं वृक्षः वर्तते। कथमस्ति? प्रतिक्षणम् अन्यथा स्वभावः। प्रतिक्षणम् इत्युक्ते सदा सर्वदा। अन्यथा स्वभावः यथा स्वभावः अस्ति सः स्वभावः परिवर्तितः भवति। वयं सर्वरीत्या द्रष्टुं शक्नुमः, न केवलम् एकरीत्या एव स्वभाव परिवर्तनं। देहस्य बाह्यलक्षणं पश्यामः चेत् परिवर्तनम् अस्ति। बाल्यावस्थायाः देहः अर्थात बाल्यावस्थायां शरीरं यथा भवति तथा शरीरं बाल्यावस्थायामपि प्रतिक्षणं परिवर्त्यते। अतः देहस्य भिन्न भिन्न लक्षणानि स्वरूपाणि विकसितानि भवन्ति। पुनः एतत् वयम् एवं सद्यः अवगन्तुं न शक्नुमः, परन्तु प्रतिक्षणं परिवर्तनम् अस्ति। कञ्चन वैज्ञानिकं पृच्छामः चेत् सः वदेत्, डॉक्टर वक्तुं शक्नोति कथं प्रतिक्षणं परिवर्तनम् अस्ति। प्रतिक्षणम् इत्युक्ते प्रतिक्षणम् एतस्य क्षणं क्षणं परिवर्तनम् इति बाह्यदेहदृष्ट्या। इदानीं सूक्ष्मदेहदृष्ट्यापि पश्यामः चेत् मनः इत्यादिकम् एकस्मिन् क्षणे तुष्टः क्षणे रुष्टः, कदाचित् बहु प्रसन्नः अस्ति, कदाचित् अनुक्षणं तस्य सर्वः आनन्दः गच्छति। परिवर्तनं। बुद्धि कदाचित् बहु कार्यं करोति, कदाचित् न करोति। कदाचित् क्रोध संपन्ना बुद्धि भवति, कदाचित् हर्ष संपन्ना बुद्धि भवति, कदाचित् शांता बुद्धि भवति,
प्रतिक्षणं परिवर्तनमसि सर्वरीत्या। अतः प्रतिक्षणम् अन्यथा स्वभावः। अन्यथा स्वभावः इत्युक्ते मूलं स्वभावं त्यजति इति, भिन्नस्वभावेन तिष्ठति। एवं माया मरीचि उदक गंधर्व नगरादिवत् दृष्ट नष्ट स्वभावः इत्युक्ते माया। माया कथमस्ति? कश्चन ऐन्द्रजालिकः यदा इन्द्रजालं प्रदर्शयति तदा प्रतिक्षणं भिन्नं भिन्नं रूपं दर्शयति, भिन्नं भिन्नं दृश्यम् आनयति। एकस्मिन् लघु मंचे सभागारे गजमानयति, विमानमानयति। तत्सर्वं कथं संभवति? कुतः प्रविष्टं? प्रवेशद्वारं पश्यामः चेत् 10 जनाः अपि समकालं गन्तुं न शक्नुवन्ति। तत्र कथम् एवं? परन्तु दर्शयति। वास्तविकं किं नास्ति। अतः माया। मरीच्युदकं, मृगमरीचिका, मरीचिकायाम् अर्थात मरुभूमौ जलदर्शनं भवति। तत्र किं वास्तविकं? कापि वास्तविकता नास्ति। एवं गंधर्वनगरम, गंधर्वनगरम आकाशे यथा एकं नगरं दृश्यते, गंधर्वनगरम। अथवा सामान्यतः प्रश्नः वा शुभा भगिनी? यदा गंधर्वनगरम, गंधर्वनगरम इत्युक्ते सामान्यम् उदाहरणं पश्यामः चेत् कदाचित् एवं जगति व्यवहारे अपि केचन जनाः आगच्छन्ति, रात्रौ आगताः, प्रांगणे टेंट सर्वं स्थापयित्वा स्थिताः। दिनद्वयानन्तरं दृष्टं चेत् कोऽपि नास्ति। एवमेव गन्धर्वनगरम् इति उच्यते। गन्धर्वादयः आगच्छन्ति अटनाय। इदानीं तु कलियुगे तेषां दर्शनं नास्ति, पूर्वं भवन्ति स्म, आगच्छन्ति स्म। अतः महाभारते अपि कथासु आगच्छति, दुर्योधनादयः बद्धाः आसन् गन्धर्वद्वारा। चित्ररथ इत्यादि गन्धर्वानाम् उल्लेखः अस्ति। इदानीं कलियुगे तेषां दर्शनं नास्ति। ते गन्धर्वादयः आगच्छन्ति स्म। तेषाम् अनुक्षणम् आगत्य आकाशमार्गेण कुतः आगताः, आगत्य एकं नगरं स्थापितम्, अनन्तरं कुत्र गताः ते किमपि वक्तुं न शक्नुवन्ति। अतः गन्धर्वनगरादिवत्। अथवा आकाशे मेघान् पश्यामः, तदा मेघेषु अपि कदाचित् गजादयः दृश्यन्ते, गजः भवति, कदाचित् नगरम् इव प्रतिभाति। एवम् इति कल्पनाः सन्ति। अतः गन्धर्वनगरादिवत्, यथा गन्धर्वनगरं तथा एतेषां नगराणां स्थितिः कथं भवति? दृष्टनष्टस्वरूप इत्युक्ते इदानीं दृष्टम्, अग्रिमकाले नष्टं न सन्ति। दृष्टनष्टस्वरूपत्वाद् एते अवसाने च यदा एतेषां समाप्ति भवति तदा वृक्षवत् अभावात्मकः। अयं संसारः अपि यथा वृक्षः अद्य अस्ति श्वः न तिष्ठति, तथैव वृक्षवत् एतदपि कथमस्ति? ब्रह्माण्डं जगत् अभावात्मकः, अभावस्वरूपः वर्तते। पुनः कीदृशः अस्ति? कदलीस्तम्भवत् निस्सारः। कदलीफलं खादामः खलु वयं? कदलीफलस्य वृक्षः भवति। वृक्षं स्वीकृत्य बाल्यकाले ममापि एवं जिज्ञासा एकवारं जाता आसीत्। गृहे कदलीफलवृक्षाः आसन्। अतः कदलीफलानि यदा निष्कासितानि मम प्रश्नः अभवत्, कदलीफलं कुतः आगच्छति, अन्तः किं वर्तते, कथं वर्तते इति द्रष्टुम् अहं तस्य स्तण्डं, कदलीफलस्य वृक्षं स्तण्डमूलं स्वीकृत्य अनन्तरम् एकैकं निस्सारयामि। सर्वं निष्कास्य अन्ततो गत्वा दृष्टं चेत् किमपि नासीत्। निष्कासयामि, पुनः तथैव निष्कासितं, पुनः तथैव निष्कासितम्, अन्ततो गत्वा किमपि न प्राप्तम् इत्युक्ते सारहीनम्। तो कदली वृक्षवत्, कदली बहिः दृश्यते परन्तु वृक्षं पश्यामः चेत् निस्सारः। कदली वृक्षवत् निस्सारः इति। कदली स्तंभवत् निस्सारः। अनेक शतपाखंड बुद्धि विकल्पास्पदः। इदानीम् एतस्य जगतः विषये
बहवः बुद्धिमन्तः सन्ति, तेषां भिन्न भिन्न रूपकल्पना। कश्चन किं वदति, सत्यम् एतत् स्वरूपं सत्यात्मकं जगत्। कश्चन कथं वदति, न माया रूपं। कश्चन कथं वदति, न माया अस्ति परन्तु सत्यमस्ति। एवं भिन्न भिन्न रूपेण वदन्तः भवन्ति। इत्युक्ते यथा वृक्षः अस्ति, वृक्षं दृष्ट्वा वृक्षस्य मूलं कुत्रचित् दृष्टम्, अनन्तरं वृक्ष अयं स्थाणुः वा पुरुषो वा इति कल्पना क्रियते खलु। वृक्षं दृष्ट्वा स्थाणुः वा पुरुषो वा इति कल्पना क्रियते। एवं एतस्य जगतः अपि, जगत् दृष्ट्वा अपि भिन्न भिन्न रूपेण कल्पनाः क्रियन्ते। इत्युक्ते अयमपि संघातो वा परिणामो वा। संघात रूपः अस्ति, कार्यकरणानां संघातः अस्ति, अथवा परिणाम रूपः अस्ति। एवमेव परिणतं जातमस्ति इति। आरब्धो वा अथवा एतदेवं जातम् इति आरब्धं वा इति भिन्न भिन्न तर्कपुरुषाः सन्ति। तेषां तर्कदृष्ट्या एवं भिन्न भिन्न रूपेण निर्धारणं क्रियते। तदेव अत्र सूचितं भवति। सद्वा असद्वा, सदसद्वा। कश्चन वदति अस्ति, सदेव अस्ति। कश्चन वदति न, असदस्ति। कश्चन वदति नहीं, सदसद उभयमपि अस्ति। एवं भिन्न भिन्न रूपेण सद्वा असद्वा इत्यादि अनेकेषां शतसंख्याक पाखंड बुद्धि विकल्पानां विषयः भवति। तेषां बुद्धि कथमिति भगवान् शंकराचार्यः वदति, ते सर्वे पाखंड बुद्धयः सन्ति। इत्युक्ते वास्तवं तु न जानन्ति, किमपि किमपि कल्पयन्ति। एवमेव तेषां कदाचित् जानन्ति चेदपि अंगीकर्तुं तेषां स्वभावः नास्ति। अतः तादृशाः पाखण्डबुद्धयः ते पाखण्डबुद्धिविकल्पास्पदः। तेषां भिन्न भिन्न रूपेण विकल्प रूपेण एतस्य परमात्मनः प्राप्तिः इति भवति। तत्व विजिज्ञासुभिः अनिर्धारित तत्वः। ये तत्वं ज्ञातुम् इच्छन्ति, किमर्थं, यतोहि तत्वं तैः न ज्ञातम्। अतः अनिर्धारित तत्व जिज्ञासवः ये सन्ति, ते तत्व निर्धारणाय प्रयासं कुर्वन्ति। अतः तत्व निर्धारणाय प्रयासं कुर्वन्ति। केचन मध्ये किंचित् अवगत्य गच्छन्ति। यथा इंद्र विरोचनौ द्वौ ब्रह्मणः समीपं ब्रह्मज्ञानं प्राप्तुं गतवन्तौ। प्रथमम् उपदेशं श्रुत्वा ब्रह्मज्ञानम् अभवत् इति विचिन्त्य द्वौ प्रतिगतौ। विरोचनः इत्युक्ते असुरराजः विरोचनः, असुरराज, सः स्वराज्यं गत्वा उक्तवान्, अहम् अमृतत्वं प्राप्तवान् अस्मि, किं देहः एव अयम् एतदेव इति। अतः इन्द्रः गमनसमये मार्गे पुनः जले स्वस्य प्रतिच्छायां दृष्ट्वा पुनः विचिन्तयति। अतः प्रतिगतः, एतत्तु ब्रह्म परमात्म तत्त्वम् अमृतत्वं भवितुं नार्हति। यतः अत्र इतोपि विकल्पाः सन्ति, सन्देहः अस्ति, दुःखमस्ति एव। अतः पुनः गत्वा पुनः विचारयति। एकवारं द्विवारं त्रिवारं बहुवारं विचारयति। अन्ततो गत्वा तस्य बोधः भवति। अतः बहवः एकवारं श्रुत्वा आत्मनः निर्धारणं कृत्वा गच्छन्ति। एवमेव बहूनां स्थितिः भवति। अतः एतादृशानां द्वारा एतत् आत्मतत्त्वं ब्रह्मतत्त्वं कथमस्ति, अनिर्धारितम्, अनिश्चयात्मकम्, अनिर्धारित इदं तत्त्वः। परन्तु ये वेदान्तिनः सन्ति, विचारं कुर्वन्ति, श्रवणं कुर्वन्ति, श्रवणद्वारा प्राप्तज्ञानेन पुनः मननं कुर्वन्ति, मननद्वारा संशयनिवारणेन पुनः निधिध्यासनं कुर्वन्ति, ध्यानं कुर्वन्ति, तस्मात् ते मल इत्यादि विक्षेप निवारणेन अन्ततो गत्वा स्वस्वरूपस्य साक्षात्कारं कुर्वन्ति। अतः तेषां द्वारा कथमस्ति, वेदांत निर्धारित परब्रह्म मूल सारः।
एतद् यज्जगत् किमस्ति परब्रह्म मूलम् अस्ति परब्रह्म मूलरूपम् अर्थात एतस्य जगतः मूलं परमात्मा एव अस्ति यद्यपि एवं स्वरूपतया दृश्यते नष्टं भवति वृक्षवदस्ति सुखम दुःखम सर्वम परंतु एतस्य मूलं तु किमस्ति परमात्मा एव अस्ति परमात्मानं विहाय न किमपि संभवति एवं अविद्या काम कर्म अव्यक्त बीज प्रभवः कथम एतदुत्पन्नम् अव्यक्त बीज प्रभवः प्रभवः इत्युक्ते उत्पन्नः कथम उत्पन्नः एषः संसारः संसारवृक्षः अव्यक्त बीजात् अर्थात व्यक्तम एतद् यद् इदानीम् अस्ति तत् अव्यक्त रूपेण इत्युक्ते माया एव माया बीजात् एव माया कथमस्ति अविद्या काम कर्म इत्येव अविद्या काम कर्म एव माया अस्ति माया स्वरूपम् अविद्या अज्ञानम् अज्ञानेन कर्माणि कर्मद्वारा एव फलम् अविद् कामनाः कामनाः कर्माणि अविद्या काम कर्म इति मायायाः सन्ततिः अस्ति मायायाः परिवारः अस्ति तस्मात् मायाद्वारा अव्यक्तबीजात् प्रभवः उत्पन्नः अपर ब्रह्म विज्ञान क्रियाशक्ति द्वयात्मक हिरण्यगर्भाङ्कुरः अपर ब्रह्म विज्ञानम् इत्युक्ते अपरं ब्रह्म किम् सगुणं ब्रह्म इति परं ब्रह्म अपरं ब्रह्म निर्गुणं ब्रह्म सगुणं ब्रह्म कथं क्रियाशक्ति द्वयात्मकः अर्थात क्रियाशक्ति ज्ञानशक्ति क्रियाशक्ति युक्तः कः हिरण्यगर्भाङ्कुरः हिरण्यगर्भरूप अंकुरः एतस्य अंकुरः वृक्षस्य अंकुरः कथं हिरण्यगर्भः इत्युक्ते विराट परमात्मा एव ब्रह्मा एव इति हिरण्यगर्भः सर्व प्राणी लिंग भेद स्कंधः इत्युक्ते एतस्य स्कंधः कथं बाहुः सर्व प्राणी लिंग भेद स्कंधः सर्व प्राणिनां लिंग भेद स्कंधः इत्युक्ते सर्व प्राणिनां सूक्ष्म शरीराणि स्कंध रूपेण सन्ति अर्थात सर्व प्राणिनां सूक्ष्म शरीरम इत्युक्ते हिरण्यगर्भः एव सर्वेषां प्राणिनां सूक्ष्म स्वरूपेण वर्तते स्कंधः सर्व प्राणी लिंग भेद स्कंध तत्तत् तृष्णा जलासेकोद भूत दर्पः अहंकारः अपि वर्तते खलु दर्पः कथमयं दर्पः उद्भूतः इत्युक्ते उत्पन्नः कथम उद्भूतः जलासेकद्वारा जलासेक इत्युक्ते उत्सेकः इत्युक्ते फाउंटेन यथा फाउंटेन द्वारा वयं वृक्षेषु जलसेचनं कुर्मः खलु नलिका द्वारा जलं सर्वं सिञ्चामः यथा तथा अत्रापि एतस्य जलोत्सेकः प्राप्तः कीदृशः जलोत्सेकः अस्ति तृष्णारूपजलमस्ति कामनारूपजलमस्ति एतत् प्राप्तव्यं तत् प्राप्तव्यम् इति उत्सेकः जलोत्सेकः अतः तत् कथमस्ति जलोत्सेकः तत्तत् तृष्णा द्वारा इत्युक्ते भिन्न भिन्न कामनाः उत्पद्यन्ते कामनानां पूर्त्यर्थं वयं धावनं कुर्मः तेन एव फलं प्राप्यते तेन फलेन भोगः भवति पुनः संस्कारः अर्थात कामनानां पोषणं भवति एवं पोषणेन भिन्न भिन्न कामनाः तत्तत् तृष्णा जलोत्सेकोद्भूत दर्पः बुद्धीन्द्रिय विषय प्रवालांकुरः अत्र दर्पः इति पर्यन्तम् अस्माभिः वृक्षस्य किं दृष्टम् एकः वृक्षः अस्ति वृक्षस्य मूलानि सन्ति इदानीं वृक्षस्य स्कन्धः शाखाः सन्ति वृक्षस्य शाखाः सन्ति तदा तस्य वृक्षस्य शाखानां वृद्धिः अस्ति शाखाः वर्धन्ते शाखानां वृद्धिः अस्ति अतः
शाखानां यदा वृद्धिः अस्ति तदा तत्र मूलवृक्षः, तस्मात् मूलरूपेण शाखाः, पुनः शाखासु अपि उपशाखाः, उपशाखासु अपि उपशाखाः, उपशाखासु अपि उपशाखाः, एवं बहुविधशाखाः, तेषां पर्णानि। अतः तस्मिन् वृक्षे शाखासु वर्धनं कथं भवति? जलोत्सेकद्वारा, जलप्राप्तिद्वारा यथा वृक्षस्य वर्धनम्, अस्माकं सर्वेषां जलोत्सेकः इत्युक्ते किं? कामना। कामना द्वारा अस्माकं पुष्टि, कामना द्वारा अस्माकं पुष्टि भवति, कामना द्वारा कर्माणि भवन्ति, संस्काराः भवन्ति, पुनः कृतकर्मणां फलोपभोगाय पुनः देहः, पुनः देहः, पुनः देहः इत्युक्ते शाखा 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 शाखा, पर्णानि वृक्ष, तत्र पर्णानि पर्णानि कोपलानि, फलम् एवं कृत्वा वृक्षः यथा वर्धते तथैव अयं संसारापि प्रवृद्धः अस्ति। अतः संसारस्य एकैकमपि स्थानं पश्यामः चेत्, फलं पश्यामः चेत्, भोजनपदार्थं पश्यामः चेत्, सर्वमपि अस्माकं सर्वेषां मनुष्याणां पोषणाय इत्युक्ते कर्मफलं दातुमेव वर्तते इति। अतः एवं उत्सेक उद्भूत दर्पः, तेन अयम् अंकारः प्राप्तः। पुनः किम् अभवत्? अत्र पर्णानि सन्ति, अंकुरः, अंकुरः इत्युक्ते कथमस्ति? प्रवालाङ्कुरः, कोपलानि, तत्र शाखा भवन्ति, पुनः एकः प्रवालः भवति, प्रवालाङ्कुरः भवति, पुनः अंकुरः वर्धते, तस्मात् पत्राणि आगच्छन्ति, पुनः अंकुरः, पत्राणि, पुनः अंकुरः, पत्राणि, एवं कृत्वा वृक्षस्य भिन्न भिन्न रूपेण सर्वत्र प्रसारणं भवति। अतः तत्प्रसारणम् अस्माकं कीदृशमस्ति? बुद्धीन्द्रिय विषय प्रवालाङ्कुरः। अस्माकं प्रवालाङ्कुरः किमित्युक्ते बुद्धीन्द्रिये इत्युक्ते ज्ञानेन्द्रियाणां विषयाः। किं? रूपं द्रष्टुम् इच्छामः, चक्षुरेन्द्रिय विषयः, सुन्दरं सम्यक् श्रोतुम् इच्छामः, श्रोत्रेन्द्रिय विषयः, रसनेन्द्रिय द्वारा रसं प्राप्तुम् इच्छामः, वृद्धावस्थायां किं खादितुम् इच्छा भवति? शुगर पीडितानां, ये शुगर पीडिताः सन्ति तेषाम् ऐस् क्रीम् खादितुं महती इच्छा भवति, रसगोलकं खादितुं महती इच्छा भवति खलु। एवं वर्षाकाले यदा वृष्टिः भवति तदा भारते यदा यदा वृष्टिः भवति जनानां मुखतः आगच्छति, अद्य किं कुर्मः? पकोडा कुर्मः, पकोडा खादितुं तेषाम् इच्छा भवति, उदरस्य सामर्थ्यं नास्ति, पकोडा भक्षणीयमस्ति। अतः एतत् सर्वं किमस्ति? बुद्धीन्द्रिय विषयाः, ज्ञानेन्द्रियाणाम् एते सर्वे विषयाः। रसं प्राप्तुं रसनेन्द्रिय विषयः, स्पर्शं प्राप्तुं कोमल स्पर्शं प्राप्तुं त्वगेन्द्रिय विषयः, एवं सर्वेषाम् इन्द्रियाणां विषयः भवति। अतः एतेषाम् इन्द्रियाणां विषयः एव किमस्ति? प्रवालाङ्कुरः। एकैकम् अंकुरं गुजराती भाषायां फणगो, फणगो फूट्यो इति उच्यते। अर्थात् एकैकम् अंकुरं तत्र प्राप्यते, एकैकम् अंकुरं वर्धितं भवति इति। यथा वृक्षस्य प्रवालाङ्कुराः तथैव सर्वेषां प्राणिनामपि प्रवालाङ्कुराः एते। श्रुति स्मृति न्याय विद्योपदेश पलाशः, पलाशः इत्युक्ते पत्राणि, छन्दांसि यस्य पर्णानि, अस्य पर्णानि किं? छन्दांसि, छन्दांसि इत्युक्ते मन्त्राः, तथैव मन्त्राः, मन्त्रेषु किं? श्रुतयः स्मृतयः न्यायः इति विद्योपदेश पलाशः, एतत् सर्वम् एतस्य इति। विद्योपदेश पलाशः यज्ञदान तप आदि अनेक क्रियासु पुष्पः, पलाशः भवति चेत् पुष्पाणि अपि आगच्छन्ति खलु। पश्यतु वृक्षस्य स्वभावं। वृक्षः
शाखाः वोन्, पर्णानि, पलाशः, कोपलम्, अन्ततो गत्वा एकस्मिन् दिने तत्र वृक्षः आगच्छेत्। यथा आम्रवृक्षः अस्ति, आम्रमञ्जरी आगच्छति। आम्रमञ्जरी इति आम्रपुष्पं, पुष्पे पुनः अन्ततो गत्वा फलानि आगच्छन्ति, आम्रफलानि। आम्रफलानि भवन्ति, पुनः आम्रफले आम्रबीजः, पुनः तस्मिन्नेव एकस्य वृक्षस्य सामर्थ्यं। पुनः तस्मिन् वृक्षे कति फलानां सामर्थ्यं, कति पुष्पाणां सामर्थ्यम्। अतः यथा वृक्षेषु पुष्पाणि आगच्छन्ति, तथैव अस्माकमपि पुष्पाणि सन्ति। किं? यज्ञदान तप आदि अनेक क्रियाः। यज्ञं कुर्मः, फलं प्राप्यते। पुष्पं विना फलं कथं प्राप्यते? अतः यज्ञादिकमेव कृतपुष्पम् इति। तस्मात् पुष्पात् फलं प्राप्यते। तो यज्ञः, दानं, तपः इत्यादि अनेक क्रियाः सन्ति। एताः क्रियाः कर्माणि एव सुपुष्पाणि भवन्ति, सुन्दराणि पुष्पाणि सन्ति। एकः यज्ञः इत्युक्ते एकम् उत्तमं पुष्पम्। एकम् उत्तमं पुष्पम् इत्युक्ते नचिकेतसः पिता एकं यज्ञं कृतवान्, तस्य एकं सुपुष्पं, तस्य सुपुष्पस्य फलं किं? स्वर्गलोकप्राप्ति। एवं एकैकस्य पुष्पस्य फलं भवति। अतः एतादृश्यः एताः याः क्रियाः सन्ति, साः क्रियाः एव अस्माकं सुपुष्पाणि सन्ति। तानि एतानि सुपुष्पाणि कथं जातानि? श्रुतिस्मृत्यादि द्वारा, मंत्रादि द्वारा प्राप्तानि। अतः सुख दुःख वेदनानेक रसः। पुष्पं प्राप्तं, पुष्पे फलमपि आगतं, फलमागतं चेत् फलं भुक्तं, फलं भुक्तं चेत् संस्कारः भवेत् एव, रसः भवेत्। अतः सः रसः न तु एकरसः। मम रसः भिन्नः, भवतः भिन्नः, एकस्यैव फलस्य भिन्न भिन्न रूपेण रसप्राप्ति। कस्यचित् कृते मधुरं भवति, कस्यचित् कृते शुगर् भवति, कस्यचित् कृते स्वास्थ्यवर्धकं भवति, कस्यचित् कृते स्वास्थ्यहानिकरं भवति। एकमेव घृतं कस्यचित् कृते सम्यक्, कस्यचित् कृते कोलेस्ट्राल् भवति। एवं पश्यामः चेत् एकस्मिन्नेव रसे अनेक भोगाः, पुनः अनेकेषां कृते भिन्न भिन्न फलानां भिन्न भिन्न रसः। अतः सुख दुःख वेदना ने अनेक रसः, अनेक प्रकारेण एतस्य रसः भवति इति। एतावदत्र स्थापयामः। अग्रे पश्यामः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम। इदानीं दीपावल्याः अवकाशः दीयते।